दशमस्कन्धः अथ त्रिचत्वारिंशोऽध्यायः, 43rd chapter. श्रीशुक उवाच। अथ कृष्णश्च रामश्च चौ परन्तप मल्लदुन्दुभिर्निर्घोषम् श्रुत्वा द्रष्टुमुपेयतुः। श्रीशुक उवाच। अथ कृष्णश्च रामश्च कृतशौचो परन्तप मल्लदुन्दुभिर्निर्घोषम् श्रुत्वा द्रष्टुमुपेयतुः। द्वारं समासाद्य रङ्गद्वारं समासाद्य रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम् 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 अपश्यत् कुवलया पीडम् अपश्यत् कुवलया पीडम् अपश्यत् कुवलया पीडम् कृष्णः अम्बष्टः प्रचोदितम् कृष्णः अम्बष्ठप्रचोदितम् कृष्णः अम्बष्ठप्रचोदितम् रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम् अपश्यत् कुवलया पीडम् कृष्णः अम्बष्ठप्रचोदितम्। बद्ध्वा परिकरं शौरिः बद्ध्वा परिकरं शौरिः बद्ध्वा परिकरं शौरिः समुख्य कुटिलालकान् समुख्यकुटिलालकान् समुख्यकुटिलालकान् उवाच हस्तिपं वाचा उवाच हस्तिपं वाचा उवाच हस्तिपं वाचा मेघनादगदीरया मेघनादगभीरया मेघनादगभीरया बद्ध्वा परिकरं शौरिः समुख्यकुटिलालकान् उवाच हस्तिपं वाचा मेघनादगभीरया। अम्बष्टाम्बष्टमार्गं नौ अम्बष्ठाम्बष्ठमार्गं नो अम्बष्ठाम्बष्ठमार्गं नो वेद्यपक्रममाचिरम् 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 नो चेत् स कुञ्जरं त्वाद्य नो चेत् स कुञ्जरं त्वाद्य नो चेत् स कुञ्जरं त्वाद्य नयामि यमसादनम्। नयामि यमसादनम् नयामि यमसादनम् अम्बष्ठाम्बष्ठमार्गं नो वेद्यपक्रममाचिरम् नो चेत् स कुञ्जरं त्वाद्य नयामि यमसादनम्। एवं निर्भत्सितोऽम्बष्टः एवं निर्भत्सितोऽम्भष्टः एवं निर्भत्सितोऽम्भष्टः कुपितः कोपितं गजम् कुपितः कोपितं गजम् कुपितः कोपितं गजम् चोदयामास कृष्णाय चोदयामास कृष्णाय चोदयामास कृष्णाय कालान्तकयमोपमम् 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 एवं निर्भत्सितोऽम्भष्टः कुपितः कोपितं गजम् चोदयामास कृष्णाय कालान्तकयमोपमम्। हरीन्द्रः तम् अभिद्रुत्य हरीन्द्रः तम् अभिद्रुत्य हरीन्द्रः तम् अभिद्रुत्य करेण तरसाग्रहीत् करेण तरसा गृहीत करेण तरसा गृहीत परादिगलितः सोमुम् कराद्विगलितः सोमम् कराद्विगलितः सोमम् निहत्याङ्घ्रिष्वलीयत ज्ञान्भिष्वलीयत ज्ञान्भिष्वलीयत हरीन्द्रः तम् अभिद्रुत्य करेण तरसा गृहीत कराद्विगलितः सोमम् निहत्याङ्घ्रिष्वलीयत। सङ्क्रुद्धः तमचक्षाणः संवृद्धः तमचक्षाणः संवृद्धः तमचक्षाणः ध्यानदृष्टिः स केशवम् ध्यानदृष्टिः स केशवम्। घ्राणदृष्टिः सदेशनम्। परामृशत् पुष्करेण। परामृशत् पुष्करेण। परामृशत् पुष्करेण। तत्र सख्यविनिर्गतः। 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 संवृद्धस्तम् अचक्षाणः। घ्राणदृष्टिः सदेशनम्। परामृशत् पुष्करेण। सप्रसह्यविनिर्गतः। पुच्छे प्रगृह्यातिबलम्। पृच्छे प्रगृह्यातिबलम्। पृच्छे प्रगृह्यातिबलम्। धनुषः पञ्चविंशतिम्। धनुषः पञ्चविंशतिम्। धनुषः पञ्चविंशतिम्। विचकर्ष यथा नागम्। विचकर्ष यथा नागम्। विचकर्ष यथा नागम्। सुपर्ण इव लीनया। सुपर्ण इव लीलया। सुपर्ण इव लीलया। पृच्छे प्रगृह्यातिबलम्। धनुषः पञ्चविंशतिम्। विचकर्ष यथा नागम्। सुपर्ण इव लीलया। पर्यावर्तमानेन। पर्यावर्तमानेन। सपर्यावर्तमानेन। सव्यदक्षिणतोच्युतः। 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 बभ्रामभ्राम्यमानेन। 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 गोवत्सेनेव बालकः। गोवत्सेनेव बालकः। गोवत्सेनेव बालकः। सपर्यावर्तमानेन। सव्यदक्षिणतोच्युतः। बभ्रामभ्राम्यमानेन। गोवत्सेनेव बालकः। ततो विमुखमभ्येत्य। ततोऽभिमुखमभ्येत्य। ततोऽभिमुखमभ्येत्य। पाणिनात्यवारणम्। पाणिना हत्यवारणम्। पाणिना हत्यवारणम्। राद्रवन् पातयामास। प्राद्रवन् पातयामास। प्राद्रवन् पातयामास। दृश्यमानः पदे पदे। स्पृश्यमानः पदे पदे। स्पृश्यमानः पदे पदे। ततोऽभिमुखमभ्येत्य। पाणिना हत्यवारणम्। प्राद्रवन् पातयामास। स्पृश्यमानः पदे पदे। धावन् क्रीडया भूमौ। धावन् क्रीडया भूमौ। धावन् क्रीडया भूमौ। पतित्वा सहसा उत्थितः। पतित्वा सहसा उत्थितः। पतित्वा सहसा उत्थितः। सम्मत्वा पतितं क्रुद्धः। तं मत्वा पतितं क्रुद्धः। तं मत्वा पतितं क्रुद्धः। दन्ताभ्यां सोहनक्षितिम्। दन्ताभ्यां सोहनक्षितिम्। दन्ताभ्यां सोहनक्षितिम्। स धावन् क्रीडया भूमौ। पतित्वा सहसा उत्थितः। तं मत्वा पतितं क्रुद्धः। दन्ताभ्यां सोहनक्षितिम्। स्वविक्रमे प्रतिहते। स्वविक्रमे प्रतिहते। स्वविक्रमे प्रतिहते। कुञ्जरेन्द्रोऽत्यमर्षितः। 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 चोद्यमानो महामात्रैः। चोद्यमानो महामात्रैः। चोद्यमानो महामात्रैः। कृष्णम् अभ्यद्रवद्रुषा। कृष्णम् अभ्यद्रवद्रुषा। कृष्णम् अभ्यद्रवद्रुषा। स्वविक्रमे प्रतिहते। कुञ्जरेन्द्रोऽत्यमर्षितः। चोद्यमानो महामात्रैः। कृष्णम् अभ्यद्रवद्रुषा। समापतन्तमासाद्य। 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 भगवान् मधुसूदनः। भगवान् मधुसूदनः। भगवान् मधुसूदनः। निगृह्य पाणिना हस्तम्। निगृह्य पाणिना हस्तम्। निगृह्य पाणिना हस्तम्। पातयामास भूतले। पातयामास भूतले। पातयामास भूतले। समापतन्तमासाद्य। भगवान् मधुसूदनः। निगृह्य पाणिना हस्तम्। पातयामास भूतले। पतितस्य पदाक्रम्य। पतितस्य पदाक्रम्य। पतितस्य पदाक्रम्य। मृगे। मृगेन्द्रैव लीलया। दन्तमुत्पाट्य तेन इभम्। दन्तमुत्पाट्य तेन इभम्। दन्तमुत्पाट्य तेन इभम्। अस्थिपांश्चाहनद्धरिः। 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 पतितस्य पदाक्रम्य मृगेन्द्रैव लीलया दन्तमुत्पाट्य तेन इभम्। अस्थिपांश्चाहनद्धरिः। पृथकं द्विपमुत्सृज्य। पृथकं द्विजमुत्सृज्य। पृथकं द्विजमुत्सृज्य। दन्तपाणिः समाविशत। दन्तपाणिः समाविशत। दन्तपाणिः समाविशत। हंसन्यस्तविषाणोऽसृङ्। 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 पदबिन्दुभिरङ्कितः। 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 विरूढस्वेदकनिका। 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 वदनाबुरुहो बभौ। वदनामुरुहो बभौ। वदनामुरुहो बभौ। पृथकं द्विजमुत्सृज्य दन्तपाणिः समाविशत्। हंसन्यस्तविषाणोऽसृङ्। पदबिन्दुभिरङ्कितः। विरूढस्वेदकनिका। वदनाम्बुरुहो बभौ। कृतो गोपैः कतिपयैः। गोपैः कतिपयैः। कृतो गोपैः कतिपयैः। बलदेव जनार्दनौ। बलदेव जनार्दनो। बलदेव जनार्दनो। रङ्गं विविशतो राजन्। रङ्गं विविशतो राजन्। रङ्गं विविशतो राजन्। गजदन्तवरायुधौ। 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 कृतो गोपैः कतिपयैः। बलदेव जनार्दनो। रङ्गं विविशतो राजन्। गजदन्तवरायुधौ। मल्लानाम् अशनिः नृणां नरवरः। कल्याणाम् अशनिः नृणां नरवरः। कल्याणाम् अशनिः नृणां नरवरः। स्त्रीणां स्मरो मूर्तिमान्। स्त्रीणां स्मरो मूर्तिमान्। स्त्रीणां स्मरो मूर्तिमान्। गोपानां स्वजनः असतां क्षितिभुजाम्। गोपानां स्वजनः असतां क्षितिभुजाम्। गोपानां स्वजनः असतां क्षितिभुजाम्। भ्राता स्वपित्रो शिशुः। शास्ता स्वपित्रो शिशुः। शास्ता स्वपित्रो शिशुः। मल्लानाम् असनिः। मल्लानाम् अशनिः नृणां नरवरः। स्त्रीणां स्मरो मूर्तिमान्। गोपानां स्वजनः असतां क्षितिभुजा। शास्ता स्वपित्रो शिशुः। मृत्युः भोजपतेर्विराडविदुषा। मृत्योः भोजपतेर्विराडविदुषाम्। मृत्योः भोजपतेर्विराडविदुषाम्। सत्त्वं परं योगिनाम्। तत्त्वं परं योगिनाम्। तत्त्वं परं योगिनाम्। कृष्णीना परदेवतेति विदितः। कृष्णेन परदेवतेति विदितः। कृष्णेन परदेवतेति विदितः। रङ्गं गतः साग्रजः। रङ्गं गतः साग्रजः। रङ्गं गतः साग्रजः। मृत्योः भोजपतेर्विराडविदुषाम्। तत्त्वं परं योगिनाम्। कृष्णेन परदेवतेति विदितः। रङ्गं गतः साग्रजः। कथं कुवलया पीडम्। कथं कुवलया पीडम्। कथं कुवलया पीडम्। कृत्वा तावपि दुर्जयौ। दृष्ट्वा तावपि दुर्जयो। दृष्ट्वा तावपि दुर्जयो। कंसः मनस्यपि तदा। कंसः मनस्यपि तदा। कंसः मनस्यपि तदा। ऋतम् उद्विजे नृप। वृषम् उद्विजे नृप। वृषम् उद्विजे नृप। ऋतम् उद्विविजे नृप। बुद्धिविजय नृप ऋजं बुद्धिविजय नृप हतं कुवलया वीरं दृष्ट्वा तावतिर्जयो कंसामनस्य विदला ऋजं बुद्धिविजय नृप। पौरेजतुरङ्गगतौ महाभुजौ। गौरेजतो रङ्गगतो महाभुजो गौरेजतो रङ्गगतो महाभुजो विचित्रवेषाभरणास्रगद्वरौ। विचित्रवेषाभरणस्रकम्बरौ विचित्रवेषाभरणस्रकम्बरौ नटौ उत्तमवेषधारिणौ। यथा नटौ उत्तमवेषधारिणौ यथा नटौ उत्तमवेषधारिणौ मनक्षिपन्तौ प्रभया निरीक्षताम्। क्षिपन्तौ प्रभया निरीक्षताम् क्षिपन्तौ प्रभया निरीक्षताम् कौरेजतो रङ्गगतो महाभुजो विचित्रवेषाभरणस्रकम्बरो यथा नटौ उत्तमवेषधारिणौ मनक्षिपन्तौ प्रभया निरीक्षताम्। निरीक्ष्यता उत्तमपूरुषौ जनान्। निरीक्षता उत्तमपूरुषौ जनान् निरीक्षता उत्तमपूरुषौ जनान् मञ्जस्थिता नागरराष्ट्रका नृप। मञ्चस्थिता नागरराष्ट्रका नृप मञ्चस्थिता नागरराष्ट्रका नृप प्रहर्षवेग उत्कलित ईक्षणाननाः। प्रहर्षवेग उत्कलित ईक्षणाननाः प्रहर्षवेग उत्कलित ईक्षणाननाः स्वपूर्णतृप्तानयनैः ददाननम्। पूर्णतृप्तामयनैः ददाननम् निरीक्ष्यता उत्तमपूरुषौ जना मन्दस्थिता नागरराष्ट्रका नृप प्रहर्षवेग उत्कलित ईक्षणा जनाः पूर्णतृप्तामयनैः ददाननम्। प्रिये नमः।